श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ पञ्चदशोऽध्यायः நான்காவது ஸ்கந்தம் 15வது அத்தியாயம் ऋतु மன்னரின் திரு அவதாரமும் பட்டாபிஷேகமும் மைத்ரேய உவாச்ச அத தஸ்ய புனர்விப்ரைரபுத்ரஸ்ய மஹீபதேः बाहुभ्यां मध्यमानाभ्यां मिथुनं समपद्यत तद्दृष्ट्वा मिथुनं जातं ऋषयो ब्रह्मवादिनः ऊचुः परमसन्तुष्टा विदित्वा भगवत्कलां ऋषयः ऊचुः एष विष्णोर्भगवतः कला भुवनपालिनी इयं च लक्ष्म्या सम्भूतिः पुरुषस्यानपायिनी अयं तु प्रथमो राज्ञां पुमान् प्रथयिता यशः पृथुर्नाम महाराजो भविष्यति पृथुश्रवाः इयं च सुदती देवी गुणभूषणभूषणा अर्चिर्नाम वरारोहा पृथुमेवावरुन्धती एष साक्षाद्धरेरंशो जातो लोकरिरक्षया इयं च तत्परा हि श्रीरनुजज्ञेन पायिनी मैत्रेय उवाच प्रशंसन्ति स्म तं विप्रा गन्धर्वप्रवरा जगुः मुमुचुः सुमनोधाराः सिद्धा नृत्यन्ति स्वस्त्रियः शङ्खतूर्यमृदङ्गाद्यानेदुर्दुन्दुभयो दिवि तत्र सर्व उपाजग्मुर्देवर्षि पितॄणां गणाः ब्रह्मा जगद्गुरुर्देवैः सहाश्रुत्य सुरेश्वरैः वैन्यस्य दक्षिणे हस्ते दृष्ट्वा चिह्नं गताभृतः पादयोररविन्दं च तं वै मेने हरेः कलां यस्या प्रतिहतं चक्रम् अंशः स परमेष्ठिनः तस्याभिषेक आरब्धो ब्राह्मणैर्ब्रह्मवादिभिः आभिषेचनिकान् यस्मै आजह्रुः सर्वतो जनाः सरित्समुद्रा गिरयो नागा गावः खगामृगाः द्यौक्षितिः सर्वभूतानि समाजह्रुरुपायनं सोऽभिषिक्तो महाराजः सुवासासाद्वलङ्कृतः पत्न्यार्चिषालङ्कृतया विरेजेऽग्निरिवापरः तस्मै जहारधनधो हैमं वीरवरासनं वरुणः सलिलस्रावमातपत्रं शशिप्रभं वायुश्च वालव्यजने धर्मः कीर्तिमयीं सृजम् इन्द्रः क्रीडम् उत्कृष्टं दण्डं संयमनं यमः ब्रह्मा ब्रह्ममयं वर्म भारतीहारमुत्तमं हरिसुदर्शनं चक्रं तत्पत्न्यव्याहतां श्रियं दशचन्द्रमसिं रुद्रः शतचन्द्रं तथाम्बिका सोमो मृतमया नश्वां स्त्वष्टा रूपाश्रयं रतम् अग्निराजगवं चापं सूर्यो रश्मिमया निशून् भूः पादुके योगमय्यौ द्यौ पुष्पावलिमन्वहं नाट्यं सुगीतं वादित्रम् अन्तर्धानं च केचराः ऋषयश्च आशिषः सत्याः समुद्रशङ्कमात्मजं सिन्धवः पर्वता नद्यो रतवीतिर्महात्मनः सूतोतमागतो वन्दितं स्तोतुम् उपतस्तिरे स्तावकांस्तान् अभिप्रेत्य पृथुर्वैन्यप्रतापवान्
मेघनिर्ह्रादया वाचा प्रहसन्निदमब्रवीत्। पृथुरुवाच भोसूदहेमागतसौम्यवन्दिन् लोकेऽधुना स्पष्टगुणस्य मे स्यात् किमाश्रयो मेस्तव एष योज्यतां मामय्यभूवन् वितथा गिरो वः तस्मात् परोक्षेऽस्मत् उपश्रुतान्यलं करिष्यतस्तोत्रमपीच्य वाचः सत्युत्तमश्लोकगुणानुवादे जुगुप्सितं न स्तवयन्ति सभ्याः महद्गुणानात्मनि कर्तुमीशः कस्तावकैस्तावयते सतोऽपि तेऽस्या भविष्यन्निति विप्रलब्धो जनावहासं कुमतिर्न वेद प्रभवो ह्यात्मनस्तोत्रं जुगुप्सन्त्यपि विश्रुताः श्रीमन्तः परमोदाराः पौरुषं वा विगर्हितं वयं त्वविदिता लोके सूताद्यापि वरीमभिः कर्मभिः कथमात्मानं गापयिष्याम बालवत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुचरिते पञ्चदशोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।